ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೇ ನಮಃ. ಶ್ರೀ ವಿಷ್ಣು ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರಂ. ಹರಿಃ ಓಂ. ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ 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 ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ವ್ಯಾಸಂ ವಸಿಷ್ಠನಪ್ತಾರಂ ವ್ಯಾಸಂ ವಸಿಷ್ಠನಪ್ತಾರಂ ವ್ಯಾಸಂ ವಸಿಷ್ಠನಪ್ತಾರಂ ಶಕ್ತೇಃ ಪೌತ್ರಮಕಲ್ಮಷಂ ಶಕ್ತೇಃ ಪೌತ್ರಮಕಲ್ಮಷಂ ಶಕ್ತೇಃ ಪೌತ್ರಮಕಲ್ಮಷಂ ಪರಾಶರಾತ್ಮಜಂ ವಂದೇ ಪರಾಶರಾತ್ಮಜಂ ವಂದೇ ಪರಾಶರಾತ್ಮಜಂ ವಂದೇ ಶುಕತಾತಂ ತಪೋನಿಧಿಂ ಶುಕತಾತಂ ತಪೋನಿಧಿಂ ಶುಕತಾತಂ ತಪೋನಿಧಿಂ ವ್ಯಾಸಂ ವಸಿಷ್ಠನಪ್ತಾರಂ ಶಕ್ತೇಃ ಪೌತ್ರಮಕಲ್ಮಷಂ ಪರಾಶರಾತ್ಮಜಂ ವಂದೇ ಶುಕತಾತಂ ತಪೋನಿಧಿಂ. ವ್ಯಾಸಾಯ ವಿಷ್ಣುರೂಪಾಯ ವ್ಯಾಸಾಯ ವಿಷ್ಣುರೂಪಾಯ ವ್ಯಾಸಾಯ ವಿಷ್ಣುರೂಪಾಯ ವ್ಯಾಸರೂಪಾಯ ವಿಷ್ಣವೇ ವ್ಯಾಸರೂಪಾಯ ವಿಷ್ಣವೇ ವ್ಯಾಸರೂಪಾಯ ವಿಷ್ಣವೇ ನಮೋ ವೈ ಬ್ರಹ್ಮನಿಧಯೇ ನಮೋ ವೈ ಬ್ರಹ್ಮನಿಧಯೇ ನಮೋ ವೈ ಬ್ರಹ್ಮನಿಧಯೇ ವಾಸಿಷ್ಠಾಯ ನಮೋ ನಮಃ ವಾಸಿಷ್ಠಾಯ ನಮೋ ನಮಃ ವಾಸಿಷ್ಠಾಯ ನಮೋ ನಮಃ ವ್ಯಾಸಾಯ ವಿಷ್ಣುರೂಪಾಯ ವ್ಯಾಸರೂಪಾಯ ವಿಷ್ಣವೇ ನಮೋ ವೈ ಬ್ರಹ್ಮನಿಧಯೇ ವಾಸಿಷ್ಠಾಯ ನಮೋ ನಮಃ. ಅವಿಕಾರಾಯ ಶುದ್ಧಾಯ ಅವಿಕಾರಾಯ ಶುದ್ಧಾಯ ಅವಿಕಾರಾಯ ಶುದ್ಧಾಯ ನಿತ್ಯಾಯ ಪರಮಾತ್ಮನೇ ನಿತ್ಯಾಯ ಪರಮಾತ್ಮನೇ ನಿತ್ಯಾಯ ಪರಮಾತ್ಮನೇ ಸದೈಕರೂಪರೂಪಾಯ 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 ವಿಷ್ಣವೇ ಸರ್ವಜಿಷ್ಣವೇ ವಿಷ್ಣವೇ ಸರ್ವಜಿಷ್ಣವೇ ವಿಷ್ಣವೇ ಸರ್ವಜಿಷ್ಣವೇ ಅವಿಕಾರಾಯ ಶುದ್ಧಾಯ ನಿತ್ಯಾಯ ಪರಮಾತ್ಮನೇ ಸದೈಕರೂಪರೂಪಾಯ ವಿಷ್ಣವೇ ಸರ್ವಜಿಷ್ಣವೇ. ಯಸ್ಯ ಸ್ಮರಣಮಾತ್ರೇಣ ಯಸ್ಯ ಸ್ಮರಣಮಾತ್ರೇಣ ಯಸ್ಯ ಸ್ಮರಣಮಾತ್ರೇಣ ಜನ್ಮ ಸಂಸಾರ ಬಂಧನಾತ್ ಜನ್ಮ ಸಂಸಾರ ಬಂಧನಾತ್ ಜನ್ಮ ಸಂಸಾರ ಬಂಧನಾತ್ ವಿಮುಚ್ಯತೆ ನಮಸ್ತಸ್ಮೈ ವಿಮುಚ್ಯತೆ ನಮಸ್ತಸ್ಮೈ ವಿಮುಚ್ಯತೆ ನಮಸ್ತಸ್ಮೈ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ ಯಸ್ಯ ಸ್ಮರಣಮಾತ್ರೇಣ ಜನ್ಮ ಸಂಸಾರ ಬಂಧನಾತ್ ವಿಮುಚ್ಯತೆ ನಮಸ್ತಸ್ಮೈ ವಿಷ್ಣವೇ ಪ್ರಭವಿಷ್ಣವೇ. ನಮಃ ಸಮಸ್ತಭೂತಾನಾಂ ನಮಃ ಸಮಸ್ತಭೂತಾನಾಂ
नमः समस्तभूतानाम् आदिभूताय भूभृते आदिभूताय भूभृते आदिभूताय भूभृते अनेकरूपरूपाय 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 विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे वैशम्पायन उवाच वैशम्पायन उवाच वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण श्रुत्वा धर्मानशेषेण श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः पावनानि च सर्वशः पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् युधिष्ठिरः शान्तनवम् युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत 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 श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच किमेकं दैवतं लोके किमेकं दैवतं लोके किमेकं दैवतं लोके किं वाप्येकं परायणम् किं वाप्येकं परायणम् किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः स्तुवन्तः कं कमर्चन्तः स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् प्राप्नुयुर्मानवाः शुभम् प्राप्नुयुर्मानवाः शुभम् किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां को धर्मः सर्वधर्माणां को धर्मः सर्वधर्माणां भवतः परमो मतः भवतः परमो मतः भवतः परमो मतः किं जपन्मुच्यते जन्तु किं जपन्मुच्यते जन्तु किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात् जन्म संसारबन्धनात् जन्म संसारबन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात् भीष्म उवाच भीष्म उवाच भीष्म उवाच जगत्प्रभुं देवदेवं जगत्प्रभुं देवदेवं जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् अनन्तं पुरुषोत्तमम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः पुरुषः सततोत्थितः पुरुषः सततोत्थितः
जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यम् तमेव चार्चयन्नित्यम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च ध्यायन् स्तुवन्नमस्यंश्च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुम् अनादिनिधनं विष्णुम् अनादिनिधनं विष्णुम् सर्वलोकमहेश्वरम् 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 लोकाध्यक्षं स्तुवन्नित्यम् लोकाध्यक्षं स्तुवन्नित्यम् लोकाध्यक्षं स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् अनादिनिधनं विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञम् ब्रह्मण्यं सर्वधर्मज्ञम् ब्रह्मण्यं सर्वधर्मज्ञम् लोकानां कीर्तिवर्धनम् लोकानां कीर्तिवर्धनम् लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतम् लोकनाथं महद्भूतम् लोकनाथं महद्भूतम् सर्वभूतभवोद्भवम् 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 ब्रह्मण्यं सर्वधर्मज्ञम् लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतम् सर्वभूतभवोद्भवम् येष मे सर्वधर्माणां येष मे सर्वधर्माणां येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः धर्मोऽधिकतमो मतः धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् यद्भक्त्या पुण्डरीकाक्षम् यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चे नरः सदा स्तवैरर्चेन्नरः सदा स्तवैरर्चेन्नरः सदा येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तेजः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्तपः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यो महद्ब्रह्म परमं यो महद्ब्रह्म परमं यः परायणम् परमं यः परायणम् परमं यः परायणम् परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्
पवित्राणां पवित्रं यो पवित्राणां पवित्रं यो पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् मङ्गलानां च मङ्गलं मङ्गलानां च मङ्गलं दैवतं देवतानां च दैवतं देवतानां च दैवतं देवतानां च भूतानां यो व्ययः भूतानां यो व्ययः पिता भूतानां यो व्ययः पिता पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि यतः सर्वाणि भूतानि यतः सर्वाणि भूतानि भवन्त्यादियुगागमे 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 यस्मिंश्च प्रलयं यान्ति यस्मिंश्च प्रलयं यान्ति यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये पुनरेव युगक्षये पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्ठुप् तथा देवो भगवान् देवकीसुतः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्ठुप् तथा देवो भगवान् देवकीसुतः
अमृतांशोद्भवो बीजम् अमृतांशोद्भवो बीजम् अमृतांशोद्भवो बीजम् शक्तिर्देवकी नन्दनः शक्तिर्देवकी नन्दनः शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य त्रिसामा हृदयं तस्य त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते शान्त्यर्थे विनियुज्यते शान्त्यर्थे विनियुज्यते अमृतांशोद्भवो बीजम् शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं विष्णुं जिष्णुं महाविष्णुं विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् प्रभविष्णुं महेश्वरम् प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तम् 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 नमामि पुरुषोत्तमम् नमामि पुरुषोत्तमम् नमामि पुरुषोत्तमम् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः श्रीवेदव्यासो भगवान् ऋषिः श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् अमृतांशोद्भवो भानुरिति बीजम् अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्टेति शक्तिः देवकीनन्दनस्रष्टेति शक्तिः देवकीनन्दनस्रष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः उद्भवः क्षोभनो देव इति परमो मन्त्रः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शारङ्गधन्वा गदाधर इत्यस्त्रम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगस्सामेति कवचम् त्रिसामासामगस्सामेति कवचम् त्रिसामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः आनन्दं परब्रह्मेति योनिः आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः ऋतुः सुदर्शनः काल इति दिग्बन्धः
ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्-छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्ठेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शारङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः